तस्यां गुरुपरंपरायाम् अस्मत् परमगुरवः तथा गुरवश्च ये श्री श्री चंद्रशेखरेन्द्र सरस्वती शंकराचार्याः तथा अस्माकं गुरवः ये श्री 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 जयेन्द्र सरस्वती शंकराचार्याः एते सर्वेपि लोकोद्धारणार्थं लोकस्य उपकारार्थं धर्मस्य संरक्षणार्थं श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करमिति अभिप्रायस्य कार्यरूपेण निर्वहणार्थम् अनेक शुकस्य गीतं श्रूयते अनेक धार्मिक सामाजिक कार्याणि कृत्वा अस्माकम् इदानीमपि अन्य रूपेण अनुग्रहं वितरन्तो वर्तन्ते। तेषाम् अनुग्रहबलेन यः अद्य कार्यक्रमः सम्पन्नः तस्य वैदिकाङ्गत्वेन योगपट्टसहित नामस्य उद्घोषणमपि अङ्गभूतमिति मत्वा इदानीं या परंपरा अनुवर्तते शंकर भगवत्पादतः आरभ्य सुरेश्वराचार्याः सर्वज्ञात्म सरस्वती स्वामीपादाः इति तद् प्रभृति या परंपरा